स्थले रक्षतु वाराः स्थले रक्षतु वामनः अटभ्यां नारसिंहश्च सर्वतः पातु केशवः अगस्त्युर्माधवश्चैव मुचुकुन्दो महाबलः कपिलो मुनिरास्तिकः पञ्चेते सुखशायिनः सर्पाप सर्पभद्रं ते दूरं गच्छ महाविश जनमेजस्य जज्ञान्ते आस्तिकवचनं स्मर विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोः अतुलां तेजसः प्रभुः तिस्रो भार्याः कफलस्य दाहिनी मोहनी सती तासां स्मरणमात्रेण चौरो गच्छति निष्फलः इति रात्रि शयन् स्तुतः।